हनूपुरटकुंडल विभूषितावयशोभिनी कारणेश परमौकोटिपरिकन पदपीठि काल काल फिपाशाणकुश मरु मेखला फाल मनसी भावयामी पर ಗಂಧಸಾರ ಘನ ಸಾರು ಚಾರು ನವನಾಗವಲ್ಸವಾಹಿ ಸಾಂಧ್ಯಗ ಮಧುರಾಧಾರಣ ಸುಂದರಾನನ ಶುಚಿ ಸ್ಮಿ ಮಂಧಾರಯ ತ ವಿಲೋಚನಾ ಚಂದ್ರ ಕೃತಶೇಖರೀ ಮನಸಿ ಭಾವಯಾಮಿ परदेवताम मुखमंडल विमल गंडल विमणिमंडल हारदाम परिशोभमान कुच भार भीरुतनु मध्यम वीर गर्वहरनूपुरम मूरवैरिसहचारिणीम् मनसि भावयामि परदेवताम् भूरिभाधर कुण्डलीन्द्र मणिबद्धभूवलय पीठिकाम् वारिराशि वलय मह्नि मण्डलशरीरिणीम् वारिसारवः कुण्डलाम् गगनशेखरीम् च परमात्मिकाम् चारुचन्द्र विलोचनाम् मनसि भावयामि परदेवताम् कुण्डलत्रिविध कोण मण्डलविहार षड्दलसमुल्लसत् पुण्डरीखमुखभेदिनीम् च प्रचण्डभानु भासमुज्ज्वलाम् मुण्डलेन्दुपरिवाहितामृत मण्डलान्तमणिदीपिकाम् मनसि भावयामि परदेवताम् वारणानमयूरवाह मुखदाः वारण पयोधराम् चारणादिसुरसुन्दरी चिकुरशेखरी कृतपदाम्बुजाम् कारणाधिपति पञ्चकप्रकृति कारण पञ्चकप्रकृतिकारणप्रथम मातृकाम् वारणान्तमुख पारणाम् मनसि भावयामि परदेवताम् आगमप्रणवपीठिकाममलवर्णमङ्गल शरीरिणीम् आगमावयवशोभिनीमखिल वेदसार कृतशेखरीम् मूलमन्त्रमुखमण्डलम् मुदितनादबिन्दुनवयौवनाम् मातृकाम् त्रिपुरसुन्दरीं मनसि भावयामि परदेवताम् कालिकातिमिरकुन्तलान्तघन भृङ्ग मङ्गल विराजिनीम् चूलिका शिखर मालिका वलय सौरभाम् वालिका मधुर मनोहरानन सरोरुहाम् कालिकामखिल नायिकाम् मनसि भावयामि पददेवताम् पद्मकान्ति पदपाणि पल्लवपयोधरान सरोरुहाम् पद्मरागमणिमेखलावलयनी मेखराबलयनी विशोभित नितम्बिनी पद्मसम्भव सदा शिवान्तमय पंचरत्न पद पीठिका पद्मिनी प्रणव रूपिणी मनसी भावयामि परदेवतां आवाहन न जानामि न जानामि विसर्जनम पूजा विधि न जानामि त्वंगति परमेश्वरी अज्ञानाद् विस्मृते भ्रांजायन्यो नमधिकं कृतं तत्सर्वं क्षम्यतां देवि परमेश्वरी सापराधोस्मि शरणं प्राप्तस्त्वां जगदंबिके इदानीं मनुगं क्योहं तथा कुरु जानामि धर्मम न च मे प्रवृत्तिर्जानाम्य धर्मम न निवृत्तिः त्वया हृदन्तस्थितया महेशि यदा नियुक्तोऽस्मि तथा करोमि स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण मही महीम् महीषाः शुभमस्तु नित्यम् लोकाः समस्ताः